सागरातमोदकं सदा विमुक्तिसाधकं कलाधरावपुंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न केतरातिभीकरं न भोतितार्कभास्वरं नमः सुरारिनिर्जरं नताधिकापदुत्तरम् सुरेश्वरं निधीश्वरं खगेश्वरं गणेश्वरं महेश्वरं तमासरे परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तधैर्यगुञ्जरं तरेतरोदरं परं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् अकिञ्चनाधिमाचनं चिरन्तनोदिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वजर्वणम् प्रपञ्चनाशबीजनं धनञ्जयादिभूषणं कपोलधानवारणं भजे पुराणवारणम् निधान्तकान्तमन्तकान्तदन्तकान्तकात्मजम् अचिञ्चरूपमन्तहीनदन्तराय गृन्तरम् रुदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। ॐ श्री महागणाधिपतये नमः।